ओम श्री परमात्मने नमः। गीताभ्यासे 15-7 ममैवांशो जीवलोके ममैवांशो जीवलोके जीवभूतः सनातनः। पदच्छेदे मम एव अंशः जीवलोके जीवभूतः सनातनः। मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। पदच्छेदे मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति. वाक्यांशशः विश्लेषण. I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः. जीवलोके जीवभूतः सनातनः अंशः मनःषष्ठानि प्रकृतिस्थानि इन्द्रियाणि मम एव कर्षति. The phrase जीवलोके जीवभूतः in 1a is adjectival of anshaha in 1b. In turn, subjectival of karshati in 1b. अन्वयशः शब्दाभ्यासः. जीवलोके जीवभूतः ममैव सनातनः अंशः प्रकृतिस्थानि मनःषष्ठानि इन्द्रियाणि कर्षति. जीवलोके जीवलोक पुल्लिंगम सप्तमी एकवचनम. जीवानां लोकः जीवलोकः षष्ठी तत्पुरुषः. जीवानां जीव विशेषणम् अत्र पुल्लिंगम षष्ठी बहुवचनम्. जीव एडजेक्टिव. जीव कर्तरि क लिविंग एक्सिस्टिंग. जीवपुत्रे निवर्तस्व. दिस इज फ्रॉम रामायण. असच्च सज्जीवम अजीवमन्यत् फ्रॉम भागवतम. जीवः, the principle of life, the vital breath, life, soul. Gata jiva, jivatyaga, jivasha, etc. The individual or personal soul enshrined in the human body and imparting to it life, motion and sensation, called Jivatman, as opposed to Paramatman, the supreme soul. Sampadyate gunairmukto जीवो जीवम विहाय माम. जीवो जीव विनिर्मुक्तो गुणैश्चाशय संभवैः. Again from Bhagavad. Here Jiva is equal to Linga Sharir. Jiva, life, existence, a creature, living being. Loka, Loka, living being seems to be a good meaning. Loka, Loka, Pullingam, Prathama Ekvachanam. Loka, Lokyate asau, Lok, Ghai. The world, a division of the universe. Roughly speaking, there are three lokas: Swarga, Prithvi and Patal. But according to fuller classification, the lokas are 14. 7 higher regions rising from the earth one above the other. That is Bhurloka, Bhuvarloka, Swarloka, Maharloka, Janarloka, Taparloka and Satyaloka or Brahmaloka. And 7 lower regions descending from the earth one below the other. That is Atala, Vitala, Sutala, Rasatala, Talatala, Mahatala and Patala. General meaning of Loka is the human race, the earth, terrestrial world, Bhuloka, Ihaloke in this world, opposite of Paratra. Loka, the people or subjects, opposite of the king. Swasukhanirabhilasha khidyase lokahetu. Jivabhuta, Jivabhuta विशेषण. अत्र पुल्लिंगम प्रथमा एकवचनम. जीवः भूतः जीवभूतः प्रथमा तत्पुरुषः. भूतः भूधातोः क्त विशेषणम. भूत हैपन. अत्र पुल्लिंगम प्रथमा एकवचनम. मम अस्मत् सर्वनाम षष्ठी एकवचनम. एव अव्ययम ओनली. सनातन सनातन इटर्नल विशेषणम. अत्र पुल्लिंगम प्रथमा एकवचनम. अंशः अंश पार्ट पुल्लिंगम प्रथमा एकवचनम. प्रकृतिस्थानि प्रकृतिस्थ विशेषणम. अत्र नपुंसकलिंगम द्वितीया बहुवचनम. प्रकृत्यां तिष्ठति इति प्रकृतिस्थम.
उपपद तत्पुरुष प्रकृत्यां प्रकृति नेचर स्त्रीलिंगम सप्तमी एकवचनम तिष्ठति स्था धातोः लटि प्रथम पुरुषाय एकवचनम स्था ष्ठा गति निवृत्तौ टू स्टे टू स्टैंड भ्वादिः प्रथमगणीयः परस्मैपदी अकर्मकः अनिट् मनःषष्ठानि मनःषष्ठ विशेषणम् अत्र नपुंसकलिङ्गं द्वितीया बहुवचनं मनः षष्ठं येषां तानि मनःषष्ठानि बहुव्रीहि मनः मनस् माइंड नपुंसकलिङ्गं प्रथमा एकवचनं षष्ठं षष्ठ सिक्स्थ विशेषणम् अत्र नपुंसकलिङ्गं प्रथमा एकवचनम् इंद्रियाणि इंद्रिय ऑर्गन नपुंसकलिङ्गं द्वितीया बहुवचनं कर्षति कृष् धातोः लटि प्रथमपुरुषः एकवचनं कृष् कृषं विलेखने भ्वादिः प्रथमगणीयः परस्मैपदी द्विकर्मकः अनिट् टू फार्म टू प्लो टू कल्टिवेट अन्वयार्थः ओवरऑल मीनिंग जीवलोके जीवभूतः ममेव सनातनः अंशः प्रकृतिस्थानि मनःषष्ठानि इंद्रियाणि कर्षति. It is verily a part of my eternal omnipresence, which gets livingness in the region of living beings, drawing from the nature those organs which have the mind as their sixth. Chando Vishleshana. Mamayvangsho जीवलोके अष्टक्षाणि जीवलो एतेषां मात्राः द्वे एका द्वे जीवभूतः सनातनः अष्टक्षाणि सनात एतेषां मात्राः एका द्वे एका मनःषष्ठानि इंद्रियाणि अष्टक्षाणि नीन्द्रिया एतेषां मात्राः द्वे एका द्वे प्रकृतिस्थानि कर्षति अष्टक्षाणि निकर्ष एतेषां मात्राः एका द्वे एका प्रथम तृतीय पादयोः अपवादः अन्यथा अस्मिन् पंचदशाध्याये सप्तमे श्लोके अनुष्टुप् छन्दः स्वाध्याय नोट्स ऑफ सेल्फ स्टडी. As is well known, we have pancha karmendriyani and pancha jnanendriyani. The manashasthani indriyani mentioned here are of course the pancha jnanendriyani. These receive signals from nature. Mind, manaha, is the processor, rather the CPU in computers. Maybe in the interpretation of mama eva sanatana anshaha prakritisthani manashasthani indriyani karshati, the phrase prakritisthani indriyani karshati can be taken to mean receives and processes the signals from nature. Interrelaya, the word indriyani meaning the signals. This study is complete with Padachhedaha, Vakyamshashaha Vishlešanam, Shabdabhyasaha, Chando Vishlešanam, Anvayarthaha, and notes of self-study. The text can be read and downloaded from my blog post, to which links are given in the description box. Shubhamastu.